कृष्णाय यादवेन्द्राय ज्ञानमुद्राय योगिने नाथाय रुक्मिणीशाय नमो वेदान्तवेदिने अभ्रमं भङ्गरहितमजडं विमलं सदा आनन्दतीर्थमतुलं भजे तापत्रयापहम् सपद्मनाभतीर्थार्कगोगुणोऽस्तु दृशे ममान तत्त्वमार्गे गमनं विना यदुपजीवनम् आनन्दतीर्थोपदिष्टो निधिर्नारायणाह्वयः प्रदर्शितो येन सम्यक् जयतीर्थं तमाश्रये अस्मद्गुरुसमारम्भां टीकाकृत्पादमध्यगां श्रीमदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् श्रीगुरुभ्यो नमः हरिः ओम्। अत्र सभायाम् उपस्थितान् मान्यान् प्रति गौरवं संसूच्य श्रीमद्भगवद्गीतायाः प्रथमाध्याये तथा द्वितीयाध्याय आरंभिक कतिपय श्लोक पर्यन्तम् अद्वैत विशिष्टाद्वैत पक्षतः यदेतत् कालपर्यन्तं निरूपितमस्ति तदुपरि कश्चन विशेषः यदि अस्माकं द्वैतसिद्धान्ते मध्वभाष्ये वा टीकायां वा टिप्पणीषु वा अधिकं निविष्टं चेत् तन्मात्रम् इदानीं निरूपयामि। दुर्योधनविषादः तत्र भीष्मेण सन्तोषीकरणम् इत्यादिकं विशिष्टाद्वैताचार्यैः इदानीं प्रतिपादितमस्ति, तदस्माकमप्यनुमतमस्ति। तदनन्तरञ्च सेनयोरुभयोर्मध्ये निविष्टेन अर्जुनेन यः स्वीयः विषादः प्रकटितः सः अद्वैताचार्यैः निरूपितः अस्ति, प्रवक्तृभिः निरूपितः अस्ति, सोऽप्यस्माकं सम्मतः अस्ति, तत्र कश्चन विशेषः नास्ति। परन्तु कश्चन इदानीं प्राथमिकः अंशः मया निरूपणीयः अस्ति। सः अंशः यद्यपि विद्वद्भिः ज्ञात एव स्यात्, परन्तु सामान्य जनताम् उद्दिश्य किञ्चित् अवश्यं वक्तव्यमिति कृत्वा, यतः इदानीं भगवद्गीतायाः प्रचारः दूरदर्शनादिमाध्यमेन क्रियमाणः अस्ति, तत्र कश्चन व्यत्यासः जनानां मनसि सञ्जायते। सः कः इत्युक्तौ, इदं सर्वमपि भगवद्गीताशास्त्रं धृतराष्ट्रसञ्जयसंवादान्तर्गतम् इदानीम् अस्माभिः दृश्यते। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः इत्येव आरभ्यते। सर्वेपि किं जानन्ति सामान्यतः लौकिकाः जनाः, विद्वांस इति न। धृतराष्ट्रसमीपे एव सञ्जयः उपविष्टः अस्ति। तत्रैव उपविष्टः सन् व्यासदत्तेन दिव्यचक्षुषा दूरस्थ कुरुक्षेत्रे प्रचाल्यमानयुद्धम् इदानीमेव पश्यन् इदानीमेव धृतराष्ट्राय निवेदयति। यथा इदानीं लैव् शो इति भवति खलु, तथा इति जनाः जानन्ति, परन्तु तथा नास्ति इति वस्तुस्थितिः अस्माकम् आचार्यैः निरूपित एव विषयः। अयं महाभारताध्ययनेन सर्वेषामपि दृश्यते। विशिष्टाद्वैताद्वैतदर्शनेपि अयं स्वीकृतः अंशः वर्तते इति मन्ये। 10 दिनपर्यन्तं भीष्मस्य सेनापत्यमासीत्। तावत्पर्यन्तं तत्रैव कुरुक्षेत्रे स्थित्वा युद्धं सम्यक् दृष्ट्वा सञ्जयः भीष्मपातानन्तरं हस्तिनापुरम् आगतः। आगत्य तत्र यत् पूर्वं सञ्जातं 10 दिनेषु यद्यत् सञ्जातं तत् सर्वमपि निवेदयति धृतराष्ट्राय। प्रथमतः संक्षेपेण वदति भीष्मपातविचारम्, अनन्तरञ्च सः उद्विग्नः पतितः, अनन्तरम् उत्थितः, अनन्तरं विस्तरेण श्रोतुम् इच्छति, अनन्तरम् अयं विचारः भवति। यथा अत एव किम् अकुर्वत सञ्जय इति आरम्भे प्रथमश्लोके भूतार्थकः लकारः अपि अत एव उपपद्यते। इममंशं विशेषेण अनवेक्ष्यैव लोके एवं प्रचारः अस्ति। तन्माभूदित्येतदर्थं
अयम् अंशः मया प्रथमतः वक्तुम् इष्यते। सामान्यतः सन्धिसमासादिकं विहाय सहजां शक्तिं प्रतिरुध्य सरलसंस्कृतभाषया वक्तुमहं प्रयते, यतः जनानाम् आनुकूल्याय भवेत्। बहुशः सरलभाषया वक्तुं प्रयते, द्राविडभाषामहं न जानामि, तस्मात् तत्र भगवद्गीताविषये अयं प्रथमतः अंशः ज्ञेयः इत्युक्त्वा, अनन्तरं यदा सामान्यतः गीताप्रवेशार्थं यदा प्रवृत्तामहे तत्र विशिष्टाद्वैताचार्यैः किञ्चित् उक्तमिति मन्ये। सामान्यतः अवबुद्धं तद् विशेषतः नावगतं द्राविडभाषायाम् उक्तमिति। तत्र गीतायां षट्कत्रयमस्ति। षट्कत्रये कः विषयः क्रमेण उक्तः अस्ति इति तैः प्रतिपादितमिति अहं मन्ये। अद्वैतपक्षतः किमस्ति इति प्रतिपादितं स्यात्, अस्माकं पक्षे कथं भवति, तत्र षट्कत्रये कः विचारः प्रस्तुतः अस्ति इत्ययं विचारः प्रथमतः अवगन्तव्यः अस्ति, यतः तदैव विषयावबोधसौकर्यं भवति। अयं विचारः स्फुटं ज्ञायते भगवत्पादप्रणीतेन गीतातात्पर्यग्रन्थेन। अस्माकम् आचार्याणाम् अस्ति भगवद्गीताम् अधिकृत्य ग्रन्थद्वयं, गीताभाष्यं गीतातात्पर्यं चेति। तत्र तात्पर्ये प्रत्यध्यायमारम्भे विशेषतः तत्तदध्यायार्थसङ्ग्रहः निरूपितः अस्ति। तत्र षट्कपरिसमाप्तिकाले एकं वाक्यमस्ति आचार्याणां, तेन इदमनुमातुं शक्यते। राघवेन्द्रस्वामिचरणैः तत् स्फुटं निरूपितमस्ति। तत्र पूर्वषट्के ज्ञानोपायोक्तिः, नाम प्रथमषट्के ज्ञानोपायोक्तिः। ज्ञानं नाम इदानीं तत्र भगवत्तत्त्वज्ञानमेव। भगवत्तत्त्वज्ञानम् इत्यत्रैव जीवस्वरूपज्ञानमप्यन्तर्भवति, यतः जीवात् भिन्नो भगवान् ज्ञेयः इति अस्माकं रीतिरस्ति। एवञ्च प्रथमषट्के ज्ञानोपायोक्तिः, ज्ञानं प्रति यः उपायः, निष्कामकर्मानुष्ठानादिः भगवत्प्रीतिकरो धर्मः, सः पूर्वषट्के निरूपितः, प्रथमषट्के निरूपितः अस्ति। द्वितीयषट्के तु तत्साध्यज्ञानस्य उक्तिः। एतादृशशुद्धकर्मानुष्ठानेन कीदृशं ज्ञानम् उत्पद्यते, ज्ञानविषयीभूतः अर्थः कीदृशो भवति, तादृशज्ञानं तु तत्तद् योग्यतानुसारेण अधिकं न्यूनं वा स्यात्। परन्तु सामान्यतः परोक्षज्ञानं यथा भवेत् तथा द्वितीयषट्के निरूपितं भगवता श्रीकृष्णेन। यस्तु प्रथमषट्कोक्तं धर्मं नानुतिष्ठति, सः द्वितीयषट्कोक्तं ज्ञानं न प्राप्नोत्येव। तृतीयषट्के किं परमवशिष्टं स्यात्, सर्वमपि निरूपितं द्वादशाध्यायत एव गीतासमाप्तिः स्यात्। अन्त्यषट्केन किं स्यादित्युक्तौ प्रागुक्तस्यैव समासव्यासाभ्यां निरूपणं कृतमस्ति। तत्र किञ्चिदंश प्रपञ्चनं जायते। तत्र पुनः कस्य अंशस्य प्रपञ्चनं, कस्य संक्षेपः इत्यादिकम् इदानीं न निरूप्यते, यतः तादृश अध्यायनिरूपणादिकं स्यात्। परन्तु एतत् षट्कत्रय सन्दर्भे अस्माकं विषयव्यवस्था अस्ति इत्येवं रीत्या ज्ञातुं शक्यते इति इयं प्रथमतः समस्तशास्त्रविषयव्यवस्था। इयं व्यवस्था तत्र सन्दर्भानुसारिणी अपि भवति इति अवश्यं ज्ञेयं भवति। यतः इदानीं प्रथमाध्यायार्थः भवद्भिः सर्वैरपि गृहीत एव अस्ति, तत्र अधिकं न वक्तव्यमस्ति इति मन्ये। विषण्णम् अर्जुनं प्रति कृष्णः तदुपदिशेत् यज्ञानेन अर्जुनः युद्धाय प्रवर्तेत। युद्धे प्रवृत्तिः तस्य स्यात् खलु, तथा वक्तव्यं किञ्चिदस्ति। यदा केवलं ज्ञानं वा, अथवा ज्ञानशब्देन ज्ञेयम् इदानीं गृह्यते, यदि ज्ञेयमात्रमुपदिशति, स्वमाहात्म्यमात्रमुपदिशति,
तेन च युद्धे प्रवृत्तिः कुतः स्यात् तस्मात् युद्धे प्रवृत्तिः यथा स्यात् तथा उपदेशं कृष्णः करोति इति सामान्य ज्ञानं जनरल नॉलेज इति उच्यते खलु तथा कृष्णः किमुपदिशति इत्युक्तौ अर्जुन विषाद योगाध्यायावलोकिनां तादृश युद्धे प्रवृत्तिः यथा स्यात् तथोपदिशति इति ज्ञायते एव एवञ्च युद्धं स्वधर्मत्वेन बोधयति अर्जुनं प्रति स्वधर्मत्वेन बोधयति कृष्णः तस्मात् तस्य अपरित्याज्यतां बोधयति तत्र एवमस्ति तस्य स्वधर्मत्वेपि तत्र त्यागे पुनः हेतुः भवति शोकः एवञ्च कृष्णः द्वयमुपदिशति इति स्वीकर्तव्यं किमिति शोकः यथा न स्यात् तथा उपदिशति नाम शोककारणमुन्मूलयति एवं तेन साकं तत्र युद्धस्य स्वधर्मत्वमपि बोधयति अन्यथा शोककारणं न स्यात् युद्धं परन्तु कुतः कुर्यां न करोमि इति वादिनं प्रति किम् उत्तरं स्यात् तस्मात् युद्धस्य स्वधर्मत्वं बोधनीयं तथा युद्धे कृते सति प्रसक्तो यः शोकः तस्य परिहारश्च करणीयः इत्येवं रीत्या द्वयीं गतिम् अनुसन्दधानः कृष्णः उत्तरं वक्तुं प्रवर्तते इति अस्माभिः अनुसन्धेयमस्ति अत्र अस्माकम् आचार्याणां प्रथमाध्याय साररूपेण भाष्ये एकं वचनमस्ति तत्र सेनयोर्मध्ये बान्धवादि मोहजाल संवृतं विषीदन्तमर्जुनं भगवान् उवाच इत्यस्ति स्फुटोर्थः वाक्यस्य परन्तु बान्धवादि मोहजाल संवृतम् इत्यस्ति खलु तस्यैव विवरणं किञ्चित् करणीयं तेन समग्रस्य प्रथमाध्यायस्य संग्रहः भवति तत्र बान्धवादि विषयः मोहो नाम विपरीतज्ञानं तत्र विपरीतज्ञानस्य पञ्चधा वा षोडा वा तत्र निरूपणं कर्तुं शक्यते इति तत्र जयतीर्थपूज्यचरणैः टीकाकृद्भिः तत्र निरूपितमस्ति अर्जुनस्य एवमस्ति ममैते एते मत्सम्बन्धिनः दुर्योधनादयः ईदृशं सम्बन्धं विशेषतः स्वमनसि न सन्निधापयन्ति परन्तु अर्जुनः स्वयम् अनुसन्धत्ते ममैते एतेषाम् अहं तेषां सम्बन्धी अहमस्मि द्वयं जातम् इदानीं ममैते अहमेतेषाम् इति द्वयम् एते च मन्निमित्तं नङ्क्ष्यन्ति इति तृतीयो मोहः एतेषां यः नाशः अग्रे युद्धे भावी सः मन्निमित्तकः इति तृतीयः अनन्तरं चतुर्थः भवति कथम् एतैर्विना अहं भवेयम् एते यदि न सन्ति तर्हि अहं भोजनादिकं कथं कुर्यां कैः सह वार्तालापं कुर्याम् इत्यादि रूपः सः चतुर्थः भवति पञ्चमः भवति पापं च मे भविष्यति युद्धे यदा कथं भीष्मं द्रोणमहं संख्ये इत्यादि रीत्या गुरुस्थानस्थितान् तान् कथमहं विनाशयेयम् इति तस्य प्रश्नः अस्ति खलु तेन च पापं मे भविष्यति इति तस्य अन्ते च षष्ठः भवति जयश्च संदिग्धः भवतु कुर्मो युद्धं तेन किं वा स्यात् जयः भवत्येव इति यदि निर्धारः भवति तर्हि जयार्थं युद्धं क्रियते इति प्रवर्तेयं परन्तु जयश्च संदिग्धः पूर्वं श्लोकस्तु उदाहृतः अस्ति तस्यैव अयम् अर्थः यद्वा जयेम यदि वा नो जयेयुः तस्मात् युद्धात् निवृत्तः सः एतादृश मोहषट्कानुसन्धानेन अथवा मोहषट्कवता अर्जुनेन विषादः प्राप्तः
विषादः नाम कः? विषादः इत्युच्यते क्वचित् अस्माकं प्राकृतभाषायामपि केचन शब्दविशेषाः प्रयुज्यन्ते, परन्तु तस्य अर्थं निरूपयितुं जनाः असमर्थाः भवन्ति। तस्मात् एतादृशपदार्थाः शास्त्रकारैः निरूप्यन्ते, यः अनुभवारूढ एव भवति। विषादो नाम कः? अत्र मोहनिमित्तकः यः शोकः, तन्निमित्तकं यत् मनोदौर्बल्यं, तादृशमनोदौर्बल्ये सति सर्वव्यापारोपरमः भवति। किमपि कर्तुं नोत्सहते सः, सर्वान् व्यापारान् परित्यज्य तूष्णीं स्थितो भवति, सः उच्यते विषादः इति। अर्जुनविषादयोगः इत्युच्यते खलु अस्माभिः। विषादो नाम कः? तस्य सर्वव्यापारोपरमः, सः उच्यते भगवद्गीतायां। किमिति? रथोपस्थ उपाविशत् इति। एवमुक्त्वा अर्जुनः संख्ये तत्र विसृज्य सशरं चापं शोकसंविघ्नमानसः रथोपस्थ उपाविशत्। एतेन सर्वव्यापारोपरमः तस्य उच्यते। परन्तु तस्य मनसि यः अयं विषादः इत्युच्यते खलु अस्माभिः, अयं विषादः तन्मूलभूतः शोकः, तन्मूलभूतश्च यः मोहः, सः अत्यल्प एव इत्यस्माभिरनुसन्धेयमत्र। अयमपरः कश्चन विशेषः अस्माकं, यतः अर्जुनः अस्ति इन्द्रावतारः। इन्द्रावतारः इत्युक्तत्वादेव सः उत्तमाधिकारी भवति। उत्तमाधिकारी नाम तत्र सः प्राप्तापरोक्षज्ञानः, तस्य अपरोक्षज्ञानम् इदानीं जातम्। तस्मात् एतादृशाः मोहाः तस्य न भवेयुरेव, परन्तु किञ्चिदेव प्रारब्धकर्मवशात्, यथा अविद्योपरमेपि अद्वैतिनाम् अविद्यालेशाद्वा संस्काराद्वा प्रवृत्तिः काचन दृश्यते इति स्वीक्रियते, तथा अस्माकमपि देवता अवतारभूतानामपि कदाचित् किञ्चिदेव प्रारब्धकर्मवशात् एतादृशाः मोहाः अत्यल्पकालं भवेयुः इति स्वीक्रियते। अर्जुनः देवतावतारः इत्येतावता तस्य अपरोक्षज्ञानं कुतः स्वीकरणीयम् इत्युक्ते तत्र प्रमाणम् आचार्यैरुदाहृतमस्ति, नैव देवपदं प्राप्ताः ब्रह्मदर्शनवर्जिताः इति। ये देवपदं प्राप्ताः सन्ति ते ब्रह्मदर्शनवर्जिताः नैव भवन्ति। तस्मात् तस्य भगवद्दर्शनमस्ति। इदञ्च कृष्णानुमतमेव। इदं सर्वमपि तात्पर्यवचनारूढमस्ति। अस्माकम् आचार्यैः तात्पर्ये एकं वाक्यम् उल्लिखितमस्ति, सर्वशास्त्रार्थसङ्ग्राहकं तत्। किमिति? तत्र साक्षादिन्द्रावतारम् उत्तमाधिकारिणम् आत्मनः प्रियतमम् अर्जुनं प्रति भगवान् उवाच इति अग्रे अन्वयः अस्ति। क्षत्रियाणां विशेषतोऽपि परमधर्मं नारायणद्विट् तदनुबन्धि निग्रहं बन्धुस्नेहात् अधर्मत्वेन आशङ्क्य ततो निवृत्तप्रायम्। एतादृशम् अर्जुनं प्रति भगवान् बोधयति। किमिति बोधयति? अयं धर्मः अयम् अधर्मः इति धर्माधर्मविभागं बोधयति। धर्माधर्मविभागे हेतुञ्च बोधयति इति त्रयम् आचार्यैः तात्पर्ये निरूपितमस्ति। कः धर्मः भवति इत्युक्तौ स्वविहितवृत्त्या भक्त्या भगवदाराधनमेव परमो धर्मः। स्वविहितवृत्त्या इत्यस्ति। क्षत्रियस्य विहितवृत्तिर्भवति नारायणद्विट् तदनुबन्धि निग्रहः। वृत्तिर्नाम जीवनोपायः इत्येकः अर्थः अस्ति। तेन साकं कर्तव्यम् इत्यपि यदि अर्थः स्वीक्रियते तर्हि कश्चन अधिकः अंशः लभ्यते। स्वविहितवृत्त्या भगवदाराधनं कर्तव्यम्। एतत् कर्तव्यम्, अन्यथा गतिर्नास्ति इति न, किन्तु भक्त्या कर्तव्यं। नाम भगवति स्नेहेन कर्तव्यं। स्नेहेन यदा करोति तत्र निष्ठा जायते कर्मकरणसमये। तद्विरुद्धः सर्वोऽप्यधर्मः।
अयम् अंशः यः धर्मपदार्थः अस्ति तत्र यः कश्चन अंशः व्यत्यस्तो भवति तर्हि सः अधर्मः जायते। भक्त्यैव करोति, भगवद् आराधनमेव करोति, यदि स्वविहितवृत्तिरेव सा न भवति तर्हि अधर्म एव। यदि स्वविहितवृत्तिमेव अनुतिष्ठति, भक्तिरेव नास्ति, भगवद् आराधनमेव कुतो भवति तस्मात् सोऽपि अधर्म एव। एवं रीत्या धर्माधर्मव्यवस्थां भगवान् बोधयति। इदानीम् अर्जुनस्य तु भगवती भक्तिरस्त्येव। सः यत् करोति तत् भगवद् आराधनरूपेण करोति, परन्तु स्वविहितवृत्त्या युद्धेन सः निवर्तमानः अस्ति। तत्र निवृत्तमेव बोधयति इति वक्तुं शक्यते, परन्तु निवृत्तमेव इति नोच्यते, यतः सः निवृत्तश्चेत् इतो गच्छेत्। यथा तत्र विराटपर्वकथायां श्रूयते खलु, उत्तरकुमारः पलायमानः अर्जुनेन आनीय सारथ्ये स्थापितः, तथा कृष्णः अर्जुनं युद्धाय प्रति आनयति इति अस्ति वा? नास्ति, तत्रैव उपविष्टः अस्ति। यत् श्रेयः तत् ब्रूहि इति खलु अर्जुनेन पृष्टं। तस्मात् निवृत्तिः मनसि एकदेशे स्फुरति, न निवृत्तिर्योग्या इत्यपि स्फुरति, तस्मात् निवृत्तप्रायम् इत्युच्यते। तादृशं प्रति भगवान् बोधयति धर्माधर्मविभागं। परन्तु प्रश्नः भवति, अयमेव कुतो धर्मः, अयमेव कुतो धर्मः? अन्यः कश्चन आगच्छति, अयं धर्मः अयम् अधर्मः इति रीत्यन्तरेण बोधयति, तदेव कुतो न स्यात् इत्युक्तौ तत्र हेतुरुच्यते भगवदधीनत्वात् सर्वस्य इति। इदं तु अस्माकं स्पष्टमेव अस्ति। एका शाला भवति, शालायाम् अस्माकं पुत्रान् वयं प्रेषयामः, तत्र कश्चन अधिपतिः भवति, सः काञ्चन व्यवस्थां तत्र निर्णयति। तादृशव्यवस्थानुसारेण वयं बद्धाः भूत्वा तत्र यदि गच्छामः तर्हि तत्र प्रवेशो लभ्यते। तथैव प्रकृतेपि इदं जगदस्ति भगवदधीनं, तत्र वयं स्मः। शालायां तु एवं भवति, इयं शाला एतत् शालागतव्यवस्था यदि अस्माकं नेष्टा तर्हि शालान्तरं प्रति गन्तुं शक्यते। परन्तु अत्र एवं गतिर्नास्ति, इदमेव जगदस्ति, जगद्भगवद्वशमेव, तत्र वयं स्मः, इतः अन्यत्र गन्तुं न शक्नुमः। अस्माकं च सत्ता प्रतीतिः प्रवृत्तिः सर्वं भगवदधीनमस्ति। तस्मात् तेन यथा आदिष्टं तथा अस्माभिः कर्तव्यं। स च एतावत्पर्यन्तम् अस्मान् अपालयत्, अग्रेपि पालयिष्यति, अस्माकं हितमेव सः बोधयति। तस्मात् अस्माकं यत् हितं भवति स एव धर्मपदाभिधेयः, सः अन्यः कः स्यात्? भगवदाराधनमेव। इदं हि तत्तज्जीवस्वरूपनिर्णयाय उपयुक्तो भवति। यः भगवति स्नेहमेव कर्तुं न प्रभवति, तस्य स्वरूपे भगवति द्वेषः अस्ति, यथा दुर्योधनः तत्रैव। तादृश दुर्योधनादिकं प्रत्यपि भगवान् इदमेव ब्रवीति, मदाराधनं कुरु इति। सः कर्तुं नेच्छति। अर्जुनादिकमपि तदेव बोधयति भगवान्, परन्तु सः तथा प्रवर्तते। अत्रैव योग्यतायाः निर्णयो जायते। तस्मात् तत्तद्योग्यता निर्णयं सम्पाद्य भगवान् स्वस्मिन् वैषम्यादिकं नास्ति इति प्रदर्श्य योग्यान् जनान् उद्धरति इत्यतो हेतोः भगवति कश्चन दोषः नास्ति, जीवांस्तु क्लेशयति इत्यपि न, तत्स्वरूपम् आविर्भूय तस्मिन् वा स्वस्मिन् वा दोषः नास्ति इति प्रदर्श्य तमुद्धरति। तेषामहं समुद्धर्ता मृत्युसंसारसागरादिति अग्रे भगवद्गीतायाम् अस्ति इति वयं विभावयामः। एवं रीत्या 2 ನಿಮಿಷ ಇದೆಯಲ್ಲ ಟೈಮ್, ಇನ್ನು 5 ನಿಮಿಷ ಇದೆ. एवं रीत्या तत्र भगवतः धर्माधर्मविभाग हेतुकथनम् अस्माभिः ज्ञेयम्। अत्र प्रत्येकम् एकैकः अपि अंशः भगवद्गीतायां कथं कथम् आयाति इत्यपि महान् प्रबन्धः अस्ति, सः इदानीं न स्पृश्यते, केवलं साररूपेण इदं मया उक्तमस्ति। एवं रीत्या यद् बोधनीयं तत्र अयं विचारः आगच्छति। भगवान् बोधयितुम् आरभते,
किमिति अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे गतासून् अगतासूंश्च नानुशोचन्ति पण्डिताः इति प्रसिद्धः श्लोकः। इत एव शास्त्रारम्भः अस्माकमस्ति। अत्र अशोच्यानन्वशोचस्त्वम् इत्यनेन आरभ्य कियत्पर्यन्तं द्वितीयाध्याये एका पेटिकासङ्गतिः इत्यादिकं तु विदुषां प्रसिद्धमेव अस्ति। तत्र पैराग्राफ् रूपेण लोके यदि विचारयामः एकस्मिन्नेव प्रकरणे पैराग्राफ् रूपेण चतुष्टयं पञ्चकं वा भवति, तथा अत्र भगवद्गीतायां द्वितीयाध्याये अशोच्यानन्वशोचस्त्वमित्यारभ्य ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि, नाम एषा ते विहिता साङ्ख्ये बुद्धिर्योगे त्विमां शृणु इति एकोनचत्वारिंशत्तमः श्लोकः 39 श्लोकसङ्ख्या भवति। ततः प्राक्तनः यः भागः अस्ति सः अर्जुनस्य शोकहेतुनिवारणेन युद्धप्रवृत्तिहेतुनिरूपणेन तत्रैव जीवेश्वरस्वरूपनिरूपणं कृतमस्ति इति पेटिका विषयः अस्माभिः बोध्यः भवति। तत्र शोकपरिहारार्थम् उद्यतः एव भगवान् जीवेश्वरस्वरूपं बोधयति। तत्र अशोच्यानन्वशोचस्त्वम् इत्यत्र कश्चन विशेषः अस्ति। अशोच्यानन्वशोचः इत्यत्र यांस्त्वम् अशोचः न ते शोच्याः इति अन्वयः स्वीकर्तव्यः भवति। यतः असिद्धम् उद्देश्यत्वेन स्वीकर्तुं न शक्यते। तस्मात् अर्जुनशोकविषयीभूताः इति उद्देश्यं स्वीकृत्य तत्र शोकार्हत्वं नास्ति, वस्तुतः शोकार्हत्वं नास्ति इत्येवं निरूपणीयं भवति। यांस्त्वम् अशोचः न ते शोच्याः इत्येवं रीत्या अन्वयः स्वीकर्तव्यः भवति। प्रज्ञावादांश्च भाषसे इत्यस्य अर्थद्वयं वर्तते। तत् प्रागेव उपाध्यायाचार्यैः निरूपितमिति पुनः तत्र नोच्यते। गतासून् अगतासूंश्च नानुशोचन्ति, अत्र किञ्चित् निरूपणीयमस्ति। यथा अगतासून् नानुशोचन्ति तथा गतासूनपि नानुशोचन्ति पण्डिताः इत्येवं रीत्या अर्थः। तत्र गतासून् अगतासूंश्च इत्यत्र अगतासून् नानुशोचन्ति इत्यस्य कः उपयोगः इति न ज्ञायते सामान्यतः, परन्तु दृष्टान्तार्थं तस्य स्वीकरणमस्ति। यथा अगतासून् नानुशोचन्ति तथा गतासूनपि नानुशोचन्ति। कुतः इति प्रश्नः भवत्येव सर्वेषामपि मनसि। अगतासवः ये भवन्ति नाम अनुत्क्रान्तप्राणाः ये जीवन्ति तेषां विषये शोकः केनापि न क्रियते, सत्यं, परन्तु तत्र यथा शोकः न क्रियते तथा उत्क्रान्तप्राणेष्वपि शोकः न क्रियते इत्यस्य का सङ्गतिः स्यात् इति सर्वेषां मनसि प्रश्नः भवति। तत्रैव अग्रिमाः श्लोकाः प्रवर्तन्ते, तन्निरूपणम् अनन्तरम्। एतावत्पर्यन्तमेव आचार्यद्वयेन इदं निरूपितमस्ति, तावत्पर्यन्तं मयापि निरूपितम्। अग्रे पुनः निरूपयामि। श्रीकृष्णाय नमः। तृतीयाध्याये आहत्य 43 श्लोकाः वर्तन्ते। तत्र प्रथमश्लोकद्वयं तु अर्जुनस्य प्रश्नात्मकम् एव वर्तते, प्रश्नात्मकः श्लोकः वर्तते।